येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वती इदानीं तदनन्तरं किम् अहं विस्मृतवती। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्री गुरुभ्यो नमः। महोदय नमो नमः। सर्वेभ्यः गौरी गणेश पर्वस्य शुभाशयाः। इदानीम् अहं भजगोविन्दस्य प्रार्थनाश्लोकं कर्तुम् इच्छामि। भजगोविन्दं श्रीशङ्कराचार्यः रचितवान्। भजगोविन्दस्य अपरं नाम शोकमृत्करम् इति चिन्तयामि। प्रथमः श्लोकः। भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति डुकुरुङ्करणे। एतः श्लोकः शङ्कराचार्यः काशीनगरे रचितवान् इति एकः कथा अस्ति। मार्गे गच्छन् शङ्कराचार्यः एकं क्षात्रम् अथवा शिष्यं व्याकरणस्य रटनं करोति स्म। तं दृष्ट्वा ये ग्रन्थं रचितवान् इति प्रसिद्धम्। पदच्छेदः। भज गोविन्दं भज गोविन्दं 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 भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति डुक्रुङ्करणे। सम्यक् अस्ति वा भगिनि? बहु सम्यक्। धन्यवादः महोदय। उत्तमं भगिनि। धन्यवादः भगिनि। बहु सम्यक्। अत्र भजगोविन्दस्य भाषा बहु सरला, परन्तु अर्थं क्लिष्टा अस्ति इति अहं मन्ये। अन्वयः। हे मूढमते त्वं गोविन्दं भज सन्निहिते काले सम्प्राप्ते सति डुकुरुङ्करणे नहि रक्षति। अन्वयरचनां करोमि वा भगिनि? यत्किमपि चिन्ता नास्ति। क्रियापदं किम्? वदामि महोदय। अन्वयरचना। अध्याकृतम् अत्र त्वं क्रियापदं भज। हे मूढमते त्वं भज। कं भज? गोविन्दं भज। नहि रक्षति किं न रक्षति डुकुरुङ्करणे। कदा न रक्षति? सम्प्राप्ते सति। कस्मिन् सम्प्राप्ते सति? काले। कीदृशी काले? सन्निहिते काले। श्लोकस्य अर्थः सामान्यजनस्य कृते रचितम् इति भासते। अत्र मूढमते अर्थम् अविवेकिना इति चिन्तयामि। ये पुरुषः सर्वदा अन्यकार्यं कुर्वन् अस्ति न तु
गोविन्दस्य स्मरणं न करोति, अन्त्यकाले अन्त्यकालः आगच्छति चेत् गोविन्दस्य स्मरणं कुरु, मोक्षं भवति इति शङ्कराचार्यः वदति अत्र। कुर्वन् अस्ति। बहु सम्यक् अस्ति। सम्यक्, बहु सम्यक्, बहु उत्तमं। एकः प्रार्थना महोदय, सर्वे एकैकं श्लोकं प्रति वर्गस्य आरम्भे भजगोविन्दं पठितवन्तः चेत् अहं भजगोविन्दस्य पठनं सम्पूर्णं पठामि इति अहं मन्ये। तु प्रतिवारं प्रतिवासरे एकमेकं नीत्वा वदामः वा? आरम्भे, आरम्भं काले सर्वे वदन्ति चेत् अहं स्क्रीन् शेर् कृत्वा वयम् आरम्भं कुर्मः। सम्पूर्ण काव्यस्य पठनं करिष्यामः। आम्, क्षम्यताम्, अत्र किञ्चित् कोलाहलमस्ति, क्षम्यताम्। भवती एकवारं वदतु, अहम् अनुवदामि। आम्, अग्रिमवासर आरभ्य किं कुर्मः, एकमेकं श्लोकं नीत्वा वदामः आरम्भकाले, तादृशं कुर्मः। इदानीं सर्वेषां कृते भवती प्रथमं वदति वा? वयं सर्वे अनुवदामः। भाग्या महोदय, महोदय एकवारं इदानीं सर्वे वदतु, अहम् अनुवदामि। वयम् अनुवदामः। आम् महोदय। एतत् बाला महोदयस्य सूचनं भगिनि। आम्, महोदय भवान् म्यूट् मध्ये अस्ति। भाग्या महोदय वदतु, अहम् अनुवदामि श्लोकम्। अनुवदति महोदय। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति जुगुरुं करणे। सम्प्राप्ते सन्निहिते काले निहिते काले नहि नहि रक्षति जुगुरुं करणे। नहि नहि रक्षति दिक्क्रं करणे। महोदय पदपरिचयमपि करोमि वा? श्लोकः सरलः अस्ति, आवश्यकं वा? न, इदानीं वयं इदानीं वार्तां प्रति गच्छामः। अग्रिमे वासरे भवती अग्रिमं कमपि वदतु, वदामः। सर्वे वदामः। बालमहोदय भवान् वदति वा सूचना? धन्यवादः महोदय। बहवः धन्यवादाः। अभिवादे, अहमस्मि बालसुब्रह्मण्यः। अत्र भवतां स्वागतम्। एतस्मिन् आर्षसेवाकेन्द्रस्य सम्भाषणवर्गस्य वार्ताप्रसारणे सम्प्रति वार्ताः। 870तमः स्वतन्त्रदिवसः सम्पूर्णे भारते 15 अगस्त दिनाङ्के आचरितः। प्रतिगृहं त्रिवर्णध्वजः इति अभियानस्य अनुसरणार्थम् अहमपि स्वगृहस्य बहिः राष्ट्रध्वजम् उन्नमितवान्। एक्सिस् बैंक इत्यनेन संस्कृतशब्दानां गुप्तशब्दरूपेण प्रयोगस्य प्रचारार्थं विज्ञापनं जारी कृतम्। तस्य नूतनविज्ञापनचलच्चित्रे ग्राहकाः संस्कृतगुप्तशब्दानां प्रयोगाय प्रोत्साहयति, यथा गुप्तशब्दः दृढः भवति।
कूटपदानि उत्पादनार्थम् अन्तर्जाले एकं जालस्थानम् अपि अस्ति। 19 अगस्त दिनाङ्के नारिकेलपौर्णिमा आसीत्। वर्षा ऋतु समाप्तम् उत्सवम् आचरितः। धीवराः वरुणदेवाय नारिकेलानि समर्प्य सागरं पूजितवन्तः। समुद्रे मत्स्यपालनकाले तान् रक्षितुं प्रार्थितवन्तः। अयं दिवस दक्षिण भारते अवनी अविटम्, उत्तर भारते श्रावणी उपकर्म इति आचरितः। यज्ञोपवीतम् एतस्मिन् दिने पर्यवर्तत। तस्मिन् दिने रक्षाबन्धनम् अपि आसीत्। भगिनी भ्रातुः कटिबन्धे सूत्रम् अबन्धनात्। भ्राता भगिन्यै उपहारम् अदत्तात्। संस्कृत दिवस अपि अवर्तत। एषः दिवस संस्कृत भाषायै समर्पितः केन्द्रितः च सन्ति। संस्कृत दिवसे संस्कृत छात्राः अध्यापकाश्च महता हर्षोल्लासेन विविध संस्कृत कार्यक्रमान् आयोजयत्। विद्यालयेषु महाविद्यालयेषु च नैकाः प्रतियोगिताः अभवत्। संस्कृत सप्ताह अपि अगस्त मासस्य 19 दिनाङ्कात् अगस्त मासस्य 25 दिनाङ्कपर्यन्तम् आचरितः आसीत्। कृष्ण जन्माष्टमी पर्व 26 अगस्त दिनाङ्के आचरितः। गणेश चतुर्थी पर्व ह्यः आचरितः। एतत् वार्ता संस्करणम् अधुना सम्पाद्यते। अभिनव वार्ताभिः सह उपस्थास्यामः। तावत् मङ्गलं भूयात्। बहु सम्यक् महोदय। बहु सम्यक्। धन्यवादाः। बहु सम्यक्। आर्षविद्याकेन्द्रस्य संस्कृतसेवा अस्ति। आम्, क्षम्यताम्। रुक्मणी महोदय नोन्दनं करोतु। किम् अभवत्? नावगतम्। रुक्मणी महोदय नोन्दनं करोति। किं करोमि? आर्षसेवा केन्द्रस्य संस्कृत वार्ता प्रसारणम्। वार्ताप्रसारणम् अग्रिमे वासरे सा करोति वा? सा करिष्यति वा? न। इदानीम् अहम् आर्षसेवा केन्द्रस्य संस्कृत प्रसारणं कृतवान्। ओह, आम्, सम्यक् धन्यवादः। कृतवान् महोदय, अभिनन्दनानि। उत्तमं, धन्यवादाः। इदानीं वयं कुत्र स्मः अस्माकं पुस्तके? समापितवन्तः वा वयं? पुटसङ्ख्या 26 महोदय। 26 वा? आं महोदय। वा? प्रथम भूतकाले बालमहोदय, अहं उक्तं वक्तुम् इष्टवती। भवान् सर्वत्र लकारप्रयोगं कृतवान्, बहु सम्यक् आसीत्। तत्र नामपदानाम् उपयोगं न कृतवान्, बहु सम्यक् आसीत्। धन्यवादाः। आम्, तत्र तु कर्मणि प्रयोग भूतकाले तत्रैव स्मः वा महोदय? आं तत्र स्थगितवन्तः महोदय। प्रथम अभ्यासः कृतवन्तः। प्रथम अभ्यासम् अभवत् वा? अपि विशेषः आरभ्य करणीयम्। ओ, तत्र वयं सम्भाषणं समापितवन्तः, पठितवन्तः। इदानीं विशेषः एव करणीयम्। आं महोदय। आम्, भवान् आरम्भं करोति वा? आं करोमि। विशेषः कर्मणि प्रयोगस्य भूतकालरूपाणि। वर्तमाने कर्तरि, भूते कर्मणि। करोति पुल्लिङ्गे एकवचनं कृतः, बहुवचनं कृताः। स्त्रीलिङ्गे कृता कृताः। नपुंसकलिङ्गे कृतं कृतानि। किं कुर्मः? क्षम्यतां महोदय, तत्र भवान् करोति इति अस्ति खलु, तत्र
तत्र महोदय। वर्तमानकाले कर्तरिप्रयोगे एकं लघुवाक्यं वदतु, तदनन्तरं पुल्लिङ्गे वाक्यद्वयं वदतु, अग्रिम पुरुषः वा महिला वा अग्रिमं पुटसङ्ख्यां स्त्रीलिङ्गे पुटसङ्ख्या 26 करोमि वा? भगिनि एतत् पुस्तकं सम्भाषणबोधिनी वा? सम्भाषणबोधिनी नास्ति महोदय, तत्र सम्भाषणसोपानं। सम्भाषणसोपानम् ओके अहं गूगल् क्लास् रूम् मध्ये स्थापितवती अस्मि, तत्र अस्तु। भवती अस्ति वा? गूगल् आम् अहम् अस्मि परन्तु पुस्तकं न मम कृते न दृष्टं वा? तत्रैव अस्ति महोदय, तत्र अहं स्क्रीन् शेर् करिष्यामि, एकनिमिषं क्षम्यतां महोदय, भवान् आरम्भं करोतु, प्रथमं कृ धातोः करोतु महोदय। वर्तमाने कर्तरि करोति, बालकः अभ्यासं करोति। सम्यक्, आम्। पुल्लिङ्गे एकवचनं, बालकेन अभ्यासः कृतः। बालकैः अभ्यासः बालकेन अभ्यासाः कृताः। बहु सम्यक्। तत्र वाक्यद्वयमपि कृदन्तप्रयोगं विना अपि करोतु, लकारप्रयोगम् उपयुज्य। उदाहरणं ददाति वा? तत्र बालकेन अभ्यासः कृतः इति भवान् उक्तवान्, समानरीत्या बालकेन अभ्यासः क्रियते इति अस्ति खलु? परन्तु क्रियते इति न, तत्र भूतकाले करणीयं खलु? भूतकाले करणीयं। कथं भवति? भूते कृतः सम्यक् अस्ति किल? न, भूते तु तत्र कृदन्तप्रयोगः अस्ति, कृतः इति, परन्तु अकरोत् इति यदि वयम् अकरोत् न क्रियते इति तत्र वन्दते इति अस्ति चेत् तत्र कथं भूतकाले वदामः? अवन्दत इति भवति खलु? अवन्दत इति भवति तु क्रियते इत्यस्य कथं भवति? अक्रियते। अक्रियत। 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 ओके। बालकेन अभ्यासः अक्रियत। बालकेन अभ्यासाः अक्रियताः। अक्रियताः। इदानीं किं कुर्मः? We have to put अष्टाध्यायी on the screen. एकनिमिषं. Let me share screen. Because this अत्र एतस्मिन् पुस्तके भूतकाले केवलं कृदन्तप्रयोगः एव अस्ति, परन्तु अस्माकं कृते तदेव तत्रैव न स्थगनं करणीयं. We should do लकारप्रयोग also. एकनिमिषम्. I don't know how to get to the अष्टाध्यायी. अष्टाध्यायी.com धातुपाठः कृ धातु क्रियते इति गच्छामि वा? एकनिमिषं. क्रियते, राङ्ग् कीबोर्ड्. क्रियते, करियते इति आगतम्। क्रियते, क्रियते इति अस्ति अत्र, तदेव खलु? नो, डुक्रिण्करणे अत्रैव अस्ति। अत्र पश्यतु, अक्रियत, अक्रियत, अक्रियन्त, अक्रियन्त। सम्यक्। तु वदतु महोदय, पुनः वाक्यद्वयमपि कृदन्त। बालकेन अभ्यासः अक्रियत, बालकेन अभ्यासाः अक्रियन्त। सम्यक्। स्त्रीलिङ्गे अग्रिमं करोति वा? स्वप्ना महोदय, भवती करोति वा? स्त्रीलिङ्गे कृ धातोः वाक्यद्वयं, तत्र एकवचने बहुवचने। I don't have the book, but okay. कृता कृताः, तत्र अत्र अस्ति महोदय, पश्यतु। कृता कृताः। बालिका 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 इति परिवर्तनम् आवश्यकं वा? अत्र कर्मणि प्रयोगः अस्ति। कर्मणि। So कर्मणि प्रयोगः means what? The कर्मपदम् अनुसृत्य एव क्रियापदं भवति, अथवा
क्रिया रूपं भवति, क्रियासूचनपदं भवति. So that krita is not about the balika, the krita is what is done. So that has to be in strilingam. So Okay. something that the balakaha does, that is in strilingam. Okay. Mala krita. Is that okay? Mala, okay. Balakena, Balakena mala krita. बालकेन माला कृता. समानरीत्या बालकेन माला अक्रियत. सम्यक्. तदनन्तरं कृताः. बालकेन मालाः कृताः. बालकेन मालाः अक्रियन्त. सम्यक्. उत्तमं. धन्यवादाः. रामचन्द्रन् महोदय, नपुंसकलिङ्गे. बालकेन किम्? अन्नं कृतं. बालकेन अन्नम् अक्रियत. बालकेन बालकाः इदानीं अन्नं बालकाः बालकैः इति भवति खलु, परन्तु तत्र बालकैः परिवर्तनम् आवश्यकं वा कर्मणि प्रयोगे? ओके. बालकाः बालकाः बालकेन ओके कर्मणि प्रयोग ओके. बालकेन अन्नं कृतानि. अन्नं कृतानि वा? अन्नं कृतं. अन्नं कृतं तु कृतानि इत्यस्य कृते किं अन्नानि इति भवति. अन्नानि कृतानि. डिफरेंट रैस् फॉर्म्स. अन्नं कृतानि. अन्नानि कृतानि. बालकेन अन्नम् अक्रियन्त. अन्नानि अन्नानि अक्रियन्त. सम्यक्. अन्नानि अक्रियन्त. तत्र केवलम् अन्नं कृतम्, अन्नानि कृतानि, अन्नम् अक्रियत, अन्नानि क्रियन्त. सम्यक्. उत्तमं. रुक्मिणी महोदय, भवान् शृणोति तत्र एकवारं कर्तरिप्रयोगे एकं वाक्यं, तदनन्तरं पुल्लिङ्गे भूतकाले. पुल्लिङ्गे भूतकाले. पुल्लिङ्गे भूतकाले श्रुतः इति दृश्यते खलु महोदय? अहं स्क्रीन्शाट् कृतवती अस्मि. आमां दृश्यते. बालकेन पाठः श्रुतः. सम्यक्. श्रु धातु वा? आम्. बालकेन पाठाः श्रुताः. इदानीं भूतकालं वा? लकारम् उपयुज्य. बालकेन पाठाः श्रूयन्ताम्. अश्रूयन्त. लोटलकार वा? लङ्लकारः. इदानीं लङ्लकारः एव स्मः. इदानीं किम् अभवत्? यदि वयं कृदन्तरूपम् उपयोगं कुर्मः, तत्र बालकेन पाठः श्रुतः इति भवति. तत्र नामपदं श्रुतः आसीत् इति तत्र लकारः भवति. he had listened to इति अस्ति. परन्तु यदि श्रुतः इति तत्र त इत्यस्य उपयोगं न करणीयम् इति चिन्तयामश्चेत्, तत्र यदि वयं लकारम् उपयोगं कर्तुम् इच्छामश्चेत् अत्र अश्रूयत. पाठः अश्रूयत. भवती वदति वा वाक्यद्वयमपि इदानीं लकारम् उपयुज्य? बालकेन पाठः अश्रूयत.
बालकेन पाठाः अश्रूयन्त। सम्यक्, अश्रूयन्त। इदानीं वयं किं द्विवचने न गतं। वी हेव् नाट् डन् एनिथिङ्ग् इन् द्विवचने द्विवचनं। न केवलम् गतं। एकवचने बहुवचने एव स्मः। बहुवचने। किमर्थम् इत्युक्ते अस्माकं संस्कृतभारती अस्ति। अस्माकं संस्कृतभारतेः किं एकवचनं एकवचनं बहुवचनं बहुवचनमेव पूर्वं कुर्मः। प्रथमं कुर्मः। परन्तु द्विवचनम् अस्माकं कृते किं भवति, एतत् करिष्यामः, तदनन्तरं पुनः गत्वा द्विवचनमपि कुर्मः। यतः संस्कृतं तु संस्कृते द्विवचनमपि मुख्यमस्ति। तदपि अवगन्तुम् आवश्यकमस्ति खलु। तो अग्रे तदपि कुर्मः। भाग्या महोदय, श्रुता श्रुताः। शृणोति श्रूयते। इदानीं श्रुता श्रुताः। ओके। बालिकया भगवद्गीता श्रुता। बालिकया भगवद्गीता अश्रूयता। बालिकया भगवद्गीताः श्रुताः। क्षम्यतां, श्रुताः। बालिका भगवद्गीताः अश्रूयन्त। पुनः वदतु महोदय। बालिकया भगवद्गीताः अश्रूयन्त। सम्यक्। भवती प्रथमवारं बालिका इति उक्तवती, तत् तस्मात् एव अहं उक्तवती। सम्यक्, क्षम्यतां मास्तु, सम्यक् उक्तवती। रमा महोदय, श्रुतं श्रुतानि। मया एकं गीतं श्रुतं। मया बहूनि गीतानि मया श्रुतानि। लकारे अश्रूयत। मया गीतं श्रूयते। मया बहूनि गीतानि श्रूयन्त। अश्रूयत। सम्यक्, उत्तमं। बाला महोदय, दृष्टः दृष्टाः। महोदय, बाला महोदय अस्ति वा? आम्। दृष्टः दृष्टाः। सः ग्रन्थः दृष्टः। सः ग्रन्थः अदृश्यत। अदृश्यत। सम्यक्। इदानीं दृष्टाः। अनन्तरं सः ग्रन्थाः दृष्टाः। सः वा महोदय? तेन ग्रन्थाः दृष्टाः। तेन ग्रन्थाः अदृश्यन्त। सम्यक्, उत्तमं। धन्यवादः। बालाजी महोदय, पुनः भवान् आरम्भं करोति वा? तत्र दृष्टा दृष्टाः। महोदय, न श्रूयते। भवान् मौखिक। क्षम्यतां महोदय। सीतया रामः दृष्टा। पुनः चिन्तयतु महोदय। दृष्टा। सीतया दृष्टा। का दृष्टा? का दृष्टा? महिला दृष्टा। सम्यक्। सीतया महिला दृष्टा। सीतया महिला अदृश्यत। सम्यक्। सीतया महिलाः दृष्टाः। सीतया महिलाः अदृश्यन्त। सम्यक्, उत्तमम्, उत्तमम्। सम्यक्। अग्रे कः? स्वप्ना महोदय, दृष्टं दृष्टानि। नपुंसकलिङ्गे। मया चित्रं दृष्टं।
मया मया चित्रम् अदृश्यत। सम्यक्। मया चित्राणि आ, चित्राणि दृष्टानि। सम्यक्। आ, मया चित्राणि अदृश्यन्त। बहु सम्यक्, उत्तमम्। आ, अग्रे अग्रे रामचन्द्रन् महोदय वा? ओके नीतः नीताः। गुरुजनाः वयं नीताः गुरुजनाः वयं ओ इदानीं किञ्चित् क्लिष्टं भवति, वदतु। ओ, गुरुजनेन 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 वयं नीताः आ, गुरुजनैः गुरुजनेन गुरुजनेन वयं अनीयामहि अनीयामहि। किमर्थम् अनीयामहि? किमर्थम् अत्र स्मः? मीन्स् बीइंग लेड बट् वयम् अत्र अस्ति खलु? So वयं we have to go to उत्तमपुरुष बहुवचनम्। उत्तमपुरुष बहुवचनेन you picked oh, we can't say vayam neetah, right? Vayam neetah will not work. Aham neetah iti vaktum shaknumaha. Okay. You can say aham neetah because it is in ekavachanam. So because you are purushaha, you can say in pullingaha, in pullinga form, you can say gurujanena aham neetah. By the guru purusha, I was led iti. Samyak. And in the same way, with the lakara form, what will you say? Gurujanena maya aniye. Aham aniye. Because the I, that is aham, is the karma padam here. So that is why that will be in prathama vibhakti. Aham. Can you say that same sentence in kartari prayoga? Kartari prayoge vaktum shaknoti va? Think of the English translation and then change it. Don't change it from there. Gurujanaha maya Nita. Mam Nita. Mam nayati. Nayati, okay. Gurujanaha mam nayati. Gurujanaha mam anayat. It is in past tense, kalu? Okay, anayata. Anayat. Because it is in kartari prayoga. So am I confusing you completely? I'm so sorry. No. Anayat. Okay. Okay. So Gurujanaha mam anayat. Convert it into karmani prayoga. Gurujanena aham aniye. Aniye. Okay. Aniye. Iti bhavati. Now do the same thing for vayam, for neetaha. You picked a hard one. So it's a good one. Vayam Gurujanaha. By whom? Gurujanaya. Gurujanena athava gurujanaihi. Gurujanaihi vayam neetaha. Gurujanena vayam aniyamahi. Gurujanaihi vayam aniyamahi. Aniyamahi. In Kartari, how will it go? Vayam. Vayam na. अस्माभिः Asman. Asmabihi. Asman. द्वितीया विभक्ति So Gurujanaha santi. Te eva idam. Gurujanaha asman anayan. Anayan. It will be vayam anayama. We led. But it is the Gurujanaha who led. So Gurujanaha anayan. Gurujanaha kan anayan. Asman anayan. Asman anayan. Tu tatra karmani prayoge gurujanaihi vayam aniyamahi.
किञ्चित् क्लिष्टमस्ति परन्तु सम्यक् अभ्यासमेव आवश्यकम् अभ्यासः आवश्यकः तत्र सर्वेषां कृते अवगतं वा सर्वेषां सर्वे सर्वे अवगतवन्तः वा अत्र सम्यक् यु पिक्ड् अ नैस् एक्साम्पल् महोदय आम् अग्रे अग्रे कः का हू वास् नेक्स्ट् ऐ एम् सो सारी ऐ फॉरगॉट रुक्मिणी महोदय वा आं भगिनि नीता नीताः नीता नीताः स्त्रीलिङ्ग नीता नीताः का नीता सारी का नीता बालिका नीता बालिका बालिका नीता मात्रा बालिका नीता इति भवति खलु माता अस्ति सा किं करोति बालिकां नयति बालिकां नयति अस्तु अस्तु तादृशं वक्तुं बट भवती किम् इच्छति मात्रे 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 वा मात्रे नो मात्रा what is मात्रे चतुर्थी विभक्ति तृतीया मात्रा for मात्रा माता माता for what is तृतीया भगिनि मात्रा इति मात्रा। चिन्तयामि मात्रा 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 बालिका नीता इदानीं लकारप्रयोगं मात्रा बालिका अनीयत सम्यक् नीताः नीताः मात्रा बालिकाः नीताः मात्रा बालिकाः अनीयन्त सम्यक् उत्तमं सम्यक् अवगतं खलु सर्वेषां कृते आम् चिन्ता नास्ति खलु? भवती विशेषण धातु एव स्वीकृतवती खलु एतानि विशेष धातु खलु करोति शृणोति आम् आम् अत्र पुस्तके एतानि सर्वाणि एव सन्ति खलु परन्तु वयम् अभ्यासं कुर्मः किं करोमि अहं तत्र गत्वा पठति इति स्वीकृत्य वयं सर्वे तत्र सर्वे सर्वाणां रूपाणाम् उपयुज्य एकमेकं वाक्यं वदामः तादृशं कुर्मः अग्रे प्रथमम् एतत् समापयामः नीतं नीतानि इति कस्याः अवसरः अग्रे भाग्या महोदय नीतं नीतानि मया पुस्तकं नीतं मया पुस्तकानि नीतानि मया पुस्तकम् अनीयत आम् मया पुस्तकानि अनीयन्त सम्यक् अत्र भगिनी मया पुस्तकम् अनीये इति सम्यक् मया पुस्तकम् अनीये इति न भवति तत्र अहम् अनीये अहम् अनीये ऐ हेव् बीन् लेड् तु गुरुजनेन आत्मनेपदी रूपं न न न तत्र आत्मनेपदी अस्ति परन्तु अत्र उत्तमपुरुषः अस्ति उत्तमपुरुषरूपम् अस्ति अस्तु इदानीम् अहं चिन्तयामि सर्वेषां कृते किञ्चित् क्लिष्टमस्ति किं कुर्मः पठति इति अस्ति खलु पठ धातु अस्ति पठति पठति इत्यस्य एकवारं पश्यामः अत्र प्रथमं किं कुर्मः अपठत् इति एकं वाक्यं वदामः तदनन्तरं कर्मणि प्रयोगे समानपदस्य वाक्यस्य कर्मणि प्रयोगे परिवर्तनं कुर्मः तादृशं सर्वमपि कुर्मः अत्र 6 सन्ति खलु सर्वेषाम् अपि कुर्मः तादृशम् अभ्यासं कुर्मः तदनन्तरम् एकम् अन्यमपि नीत्वा कुर्मः सर्वेषां कृते अभ्यासः भवति तादृशम् अग्रे कस्य अवसरः अहं विस्मृतवती क्षम्यतां भाग्या महोदय तदनन्तरं बालाजी वा बालामहोदयस्य वदतु महोदय इदानीम् अपठत् इति एकं उपयुज्य एकं वाक्यं वदतु तदनन्तरं कर्मणि रूपम् अपि अहं
पाठम् अपठत् समानम् इदानीं सः पाठम् अपठत् अपटं सः पाठम् अपठत् देन् लङ् लकार अत्र अस्ति खलु सः पाठम् अपठ्यत् पुनः वदतु इदानीं सः पाठम् अपठत् सः पाठम् अपठ्यत पुनः वदामः किं कुर्मः सः पाठम् अपठत् इति अस्ति खलु तत्र कर्ता कः सः सः इदानीं कर्मणि प्रयोगे यदा वयं परिवर्तनं कुर्मः तेन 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 पाठः अपठ्यत सम्यक् तेन पाठः अपठ्यत तु सः पाठम् अपठत् तेन पाठः अपठ्यत अग्रे रमा महोदय वा अथवा बालाजी महोदय वा क्षम्यतां मम क्रमः अस्ति यो क्षम्यतां कर्तरिप्रयोगे तु इदानीम् अपठत् इति अस्ति इदानीं द्विवचने करोतु महोदय महोदय शिष्यौ श्लोकम् श्लोकौ अपि करोतु द्वयमपि शिष्यौ श्लोकम् अपठताम् श्लोकौ अपठताम् इति वदतु शिष्यौ श्लोकौ अपठताम् इदानीं शिष्याभ्यां शिशुः खलु शिष्यभ्यां श्लोकौ अपठ्येताम् सम्यक् कर्मपदं द्विवचने भवति चेत् अत्रापि द्विवचने भवितुं भवति धन्यवादः सम्यक् उत्तमं रमा महोदय बहुवचने कर्तरि कर्तरि अपठन् अपठन् कर्मपदमपि बहुवचने ओके आवाभिः भगवद्गीता अपठन् वयं वा मया आवाभिः ओ रैट् वयम् अपठाम इति भवति तु वयम् अपठाम ओके वयम् अपठाम ओके वयं भगवद्गीता अपठाम मह्यं किं कुर्मः करोति भवती कर्मपदं बहुवचने भवतु ओके कर्मपदं बहुवचने ओ बहुवचने ओके भगवद्गीता श्लोकान् अपठाम पुनः वदतु सम्पूर्णवाक्यं वयं भगवद्गीता श्लोकान् अपठाम सम्यक् इदानीं कर्मणि अस्माभिः भगवद्गीता श्लोकाः अपठ्यन्त सम्यक् अपठ्यन्त बहुवचने अस्ति प्रथमपुरुषे अस्ति तस्मात् अपठ्यन्त सम्यक् तो इदानीं I have to give the vakyam and you guys will have to change it because otherwise it will be hard to do the parivartanam in madhyama purusha. So agre kaha ka kasya avasarah? Who's next? Bhavati va? Tu tatra kim idanim पठितुं किञ्चित् क्लेशः it is hard to read you that's the problem खलु अपठ्यताः इति तत्र because this means that त्वम् अपठ्यताः इति भवति चेत् what does it mean let's discuss that instead of making a sentence if I say त्वम् अपठ्यताः what would it mean
You study. You read. No, no, no. You This were is in you were Karmani. you were read. Oh, You were read. You were the Tvaya. object of the reading. Tvaya apatyataha. पुनः चिन्तयतु अपठ्यताः इति मध्यमपुरुषे अस्ति मध्यपुरुषः सो Ama. त्वमेव त्वम् अपठ्यताः खलु Bhavakarmani. बट् त्वं देर् इस् द कर्मपदम् सो रीडिंग इस् अहं त्वम् अपठ्यताः अहं नो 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 इट इस् त्वम् अपठ्यताः त्वम् अपठ्यताः so I have to pick a different verb no only then we'll understand no because it will become too confusing otherwise Maya tvam मया apatitaha. त्वम् अपठ्यताः so that means you were read by me Yes. does that make sense No. no so we need a different kriya padam otherwise this won't make sense so what shall we do which kriya padam Kriyapadam athava karma padam. no the karma padam has to be tvam no otherwise if the karma padam is not tvam then it cannot in bhave karmani it cannot in karmani prayoga tvam has to be the object otherwise we cannot go into madhyama purusha kalu does that make sense to be in madhyama purusha the object has to be tvam so we can go into which kriya padam shall we go into that is easy you are खादति Shalayati. pashyati iti pashyati is okay is that okay, It is okay. if we go into pashyati I know it is a slightly different rupam but apashyata will work no we can do that is that okay अदृश्यता इति तत्र किञ्चित् परिवर्तनं भवति किमर्थम् इत्युक्ते तत्र पश्यति दृश् धातु एव अस्ति खलु so but we are using tvam no adrishyatha so what I'll tell you the karmani statement you change it into kartari let's see if we can understand it by doing that okay so I'll tell you the karmani statement okay so atra kim bhavati tvam adrishyataah tu tvam maya tvam adrishyathaah iti vakyamasti maya tvam adrishyathaah tatra can you change it to karmani kartari aham tvam aham tvam adrishyatha no it will be apashyah no oh no apashyam yes. So this is confusing okay so we're taking our time and doing it this is a little bit confusing when we change the forms aham tvam apashyam aham tvam apashyam kartari maya Tvam. sorry aham tvam apashyam maya tvam apashyathaah samyak okay maya tvam apashyathaah can you pick another verb aham tvam kim aham tvam Smaryate. अपृच्छत् pritchati so can you make a statement with prich dhatu aham tvam tvam no tvam aham tvam apritcham maya tvam aprithyathaah let's check that once aprithyathaah samyak aprithyathaah you got it perfect uttamam okay agre kasya avasarah kasyaah avasarah whose मम name अवसरः इति okay so we're playing around okay so forgive me if we are doing this so let's solidify our understanding with the lakaras so idanim we want to go to dvivachanam with apricchetam so I'll give you the kartari I'll give you the karmani statement you change it into kartari and then we'll go into a different verb form also so idanim apricchetam so yuvam apricchetam aham yuvam
अपृच्छेथाम् इदानीं कर्तरिप्रयोगे वदतु Aham tvam aprichetam. Ah, You ah. said that. I asked you. Yes, yes. You I were asked asked. by me. You were asked You by were asked by me. Now I have to say kartari. कर्तरिप्रयोगे वदतु Aham tvam aprit. Oh, I said it wrong, didn't I? I said it wrong. So आम् महोदय मया can you fix my statement, Rukmani Mahodaya? Yeah, you said. So yes. you were asked by me. That's what I wanted to say. And I said it completely wrong. Maya tvam aprichet. Not tvam. Aprichyetam. That was the karmani. Karmani is Maya yuvam. Yuvam. Okay, dvivachanam. Maya yuvam aprichyetam. Aprichyetam. Now in Kartari. So now Maya aham yuyam. Yuyamna. Yuvam. Yuvam. Samanam khalu? Yuvam. समानं Aham yuvam aprichatam. Aham asmi. Atra pasha. Aham apricham. Apricham. Aham yuvam apricham. Samyak. Aham yuvam apricham. Idanim, can you say the same thing with drish dhatu, with pashyati? Drish. You want kartari? Both. Kartari, karmani. Aham yuvam adrisham. Apashyam. Apashyam. Drisham api uktum shaknoti va? Drish will become in only karmani. In kartari, it is pashyati. So apashyam. Aham yuvam apashyam. Maya tvam. Tvamna. Yuvam. Maya yuvam no. What is the dhatu was? Drish dhatu. Adrishyetam. Maya yuvam adrishyetam. Maya yuvam adrishyetam. Avagatam khalu? Kinchit bahu abhyasa. I think we can spend probably 2 lessons on this, just we can spend 2 sessions on this, just practicing with the different forms, because the problem is these forms are not used by Sanskrit Bharati when they do the teaching. And the thing is, if we are not used to these forms, if we can't understand these forms and use these forms and be fluent with them, when we read the kathas, the old kathas, and when we read the shlokas and things like that, we will not be able to understand it, right? And yes, when we speak, we can use the Kridanta forms. The Kridanta forms are quite simple. Tatra sulabharitya bhavitum arhati. Parantu asmakam krite yadi etat sarvam api na avagatam chet, we cannot say that we are learning the full language, right? The full breadth of the language. So yes, Sanskrit Bharati is very good about getting our foot into the, stepping into the whole thing. But there is so much more. And as you see, I'm making so many mistakes just like you. So for all of us, it is a good process to do this together, right? And we don't have a timetable per se. We can take our time with it. So since we are focus right now, atra idanim karmani prayoga bhutakalam eva asti. So when we are doing the bhutakalam abhyasam, why don't we do the lakara prayogam also, is what I was thinking to do. Because I think the abhyasas for Kridanta prayoga will be very simple. So what we can do is, after we finish the lakara prayoga, we can go and do the sambhashana sopanam. We can do the Kridanta prayoga abhyasas. I think we'll finish in 1 lesson. It will be easy. Tatra kimapi kleshaha nasti. But I think if we see the different forms and we form the different sentences with the different forms and be able to go between kartari and karmani for these, including the vivachanam, it will be beneficial for us. Is that okay?
सम्यक् सम्यक् अत्युत्तमम्। महोदय बहु बहु उत्तमं तादृशं कुर्मः अत्युत्तमम्। कुर्मश्चेत् आमां Ah. 2-3 classes we can do this practice महोदय exactly. And maybe even once what we can do is next class what we'll do is we'll just say the verb forms. तत्र सम्पूर्णरीत्या अदृश्यत अदृश्येताम् अदृश्यन्त तत्सर्वम् उक्त्वा तदनन्तरं we will do the conversion कर्तरि to कर्मणि कर्मणि to कर्तरि. And maybe we can even ask each other if you have the time and the opportunity, if you want to create some sentences some as complex as you want, no problem, we can do that. And we can come back next week and we can continue with this exercise. However many lessons we want. I think it's quite fun also. अस्तु भगिनि। तादृशं कुर्मः वा? Ah. Especially we don't practice lang lakara like this because we Correct. use very simple kritavan kritavati, so that's very easy. Yes, But this one we don't do. that's right. We don't do the lang lakara in both kartari and karmani Yeah, actually. karmani, correct. So it will be good to practice it. So we'll practice that for the next couple lessons. इदानीं अस्तु महोदय। अस्माकं समयः अतीतः। तु किं कुर्मः अग्रे अग्रिमवासरे का करोति श्लोकं तदनन्तरं वार्ता. Who wants to do the shloka and the varta? Anybody wants to raise their hand? Shloka I can do, Mahoday. Okay, Rukmini Mahodaya is doing the shloka. Who's doing the varta? Subhashitam vaktum shaknoti kalu. निश्चयेन. No, we do Bhaja Govindam second shloka, so we complete Bhaja Govindam. Bhaja Govindam Bhagya Bhagini karoti va? Bhagya Mahodaya, did you just want to say it or did you want the Anvaya Rachana and the meaning? What was the thing? No, I thought everybody will do one sloka each. Okay. Sarve. Is that Samyak. okay with you, Mahodaya? So we finish Bhaja Govindam, na? Let us understand Bhaja Govindam full from start to end. Okay, I'll do the second shloka then Bhaja Govindam. I'll try. No problem. You try. And we'll all Prayatanam work with it. karomi. And in fact, we can do two shlokas also because it's very simple. You see, And there Mahodaya, are 33 if you can do shlokas. one, you do one. If you can do two, you do two. Okay, Rukmini Mahodaya. Chinta nasti. Okay. Okay. Your choice. No problem. कः का वार्ता केन भवति? Who wants to do the varta? Rama Mahodaya? I will try, Mahodaya. Will you be busy? प्रयत्नं करोमि। कर्तुं शक्नोति वा? प्रयत्नं करोतु। यदि न शक्यते चेत् चिन्ता नास्ति. We will skip it next week and you can do it the week after. No problem. I am प्रयत्नं करोमि। This is a very aram class, okay? No, you didn't have the time to do it, no problem. It's all good. Okay? Tatra chinta nasti. Idanim अहं गच्छामि or not न शक्यते अहं न शक्यते भवती न कर्तुं शक्नोति वा? भवती I don't know at present इदानीं अहं न जानामि भवती प्रेषयतु यदि न कर्तुं शक्नोति चिन्ता नास्ति भवती न कर्तुं शक्नोति चेत् we will skip the varta next week and somebody else. our class kaksham if I come to class I will do that. You don't know whether I can come to class or not. Okay चिन्ता नास्ति no problem. Okay. That's what I'm saying. Okay. चिन्ता नास्ति no problem, we'll see. Okay. इदानीं my brain is gone. What do we have to say? धन्यवादाः. समापयामः. शान्तिमन्त्रम् उक्त्वा समापयामः. क्षम्यताम्. बहु दिनानन्तरं पुनः अत्र अस्मि खलु. कः वदति? रमा महोदय भवती वदति वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शान्तिः. हरिः ओम. श्री गुरुभ्यो नमः. हरिः ओम. बहवः धन्यवादाः सर्वेभ्यः. धन्यवादः महोदय. पुनर्मिलामः. पुनर्मिलामः. धन्यवादः. रेकॉर्डिंग कत्र अस्ति एंड इतना